येनाक्षरसमाम्नायमधिगम्य महेश्वरात् कृत्स्नं व्याकरणं प्रोक्तं तस्मै पाणिनये नमः। येन धूता गिरः पुंसां विमलैः शब्दवारिभिः नमश्चाज्ञानजं भिन्नं तस्मै पाणिनये नमः। वाक्यकारं वररुचिं भाष्यकारं पतञ्जलिं पाणिनिं सूत्रकारं च प्रणतोऽस्मि मुनित्रयम्। योगेन चित्तस्य पदेन वाचां मलं शरीरस्य च वैद्यकेन योपाकरोत्तं प्रपरं मुनीनां पतञ्जलिं प्राञ्जलिरानतोऽस्मि। वृत्तौ भाष्ये तथा धातुनामपारायणादिषु विप्रकीर्णस्य तन्त्रस्य क्रियते सारसङ्ग्रहः। इष्टिपिसङ्ख्यानवति शुद्धगणविवृतगूढसूत्रार्थ व्युत्पन्नरूपसिद्धिः वृत्तिकाशिका नाम। व्याकरणस्य शरीरं परिनिष्ठितशास्त्रकृत्यमेतावत् शिष्टः परिकरबन्धः क्रियते यस्य ग्रन्थकारेण। इकोझल् इति सूत्रम् अधिकृत्य वृत्तिः अस्माभिः दृष्टा वर्तते। इकः उत्तरस्य अथवा इगन्तात् धातोः परस्य झलादिः सन् किद्वद्भवति इति सूत्रार्थः वर्णितः। यत्र चिचीषति इति उदाहरणं, चिचीषति इति उदाहरणं स्मर्यते वा? चिचीषति इत्यत्र ची इति धातुः तस्य स्थाने तस्य सन्नन्तात् तस्मिन् सनिपरतः इकोझल् इति सूत्रेण सनः कित्वात् सनिपरतः विधीयमानः गुणः निषिध्यते। तस्य इकारस्य च दीर्घः भवति अज्झनगमां सनि इति सूत्रेण। एतेन चिचीषति इति रूपं सिद्ध्यति। इदानीम् इकोझल् हलन्ताच्च इति पृथक् सूत्रकरणस्य प्रयोजनं श्लोककारिकया निरूप्यते। इदं सूत्रं किमर्थं पृथक् क्रियते? इकोझल् हलन्तात् इति एकमेव सूत्रं क्रियताम् इति आक्षेपः अस्य सूत्रस्य उपरि वर्तते। इकोझल् इति पृथक् सूत्रं किमर्थं कृतं? चिचीषति इत्यादिषु गुणवारणार्थं कृतम् इति उच्यते। एवं वा? चिचीषति इत्यस्य मुख्यं प्रयोजनं इकोझल् इत्यस्य सूत्रस्य मुख्यं प्रयोजनं चिचीषति इत्यादौ गुणो मा भूत् इत्येवमर्थं। परन्तु तत्र प्रकारान्तरेण अत्र गुणस्य वारणं कर्तुं शक्यते। पृथक् सूत्रं मास्तु। हलन्ताच्च इत्यस्मिन्नेव सूत्रे इकोझल् हलन्तात् इति एवं क्रियताम्, एकमेव सूत्रं भवतु इति सूत्रकारस्य उपरि आक्षेपः वर्तते। अतः तस्य आक्षेपसमाधानानि एवं श्लोककारिकया निरूप्यते। इकः कित्वं गुणो मा भूत् दीर्घारम्भात् अनर्थकं तु ह्रस्वार्थं दीर्घाणां तु प्रसज्यते। सामर्थ्याद्य पुनर्भाव्यं रीदित्वं दीर्घसंशयं दीर्घाणान्नाकृते दीर्घे निलोपस्तु प्रयोजनम् इति कृत्वा तत्र शङ्कासमाधानानि उक्तानि सन्ति। कथमिदम् इति पश्यामः। इकः कित्वम् इति किमर्थम्? इकः कित्वं नाम इकोझल् इति सूत्रं किमर्थम् इति आक्षेपः। इकोझल् इति एकं पृथक् सूत्रं किमर्थम्? इकः कित्वं किमर्थं विधीयते? एकः परस्य सनः कित्वं किमर्थम् इति आक्षेपः क्रियते। एकसूत्रवादी नाम एकमेव सूत्रं भवतु, इकोझल् हलन्तात् इति एकमेव सूत्रं भवतु, इकोझल् इति पृथक् सूत्रं मास्तु। एके इकोझल् हलन्ताच्च इति पृथक् सूत्रं किमर्थं क्रियते? एकयोगः कुतो न? इकोझल् हलन्तात् इति एक एव योगः, तो एकमेव सूत्रं किमर्थं न कृतम् इति आक्षेपः आक्षेपति। इकः कित्वं गुणो मा भूत् इति उत्तरम्। इकः उत्तरस्य झलादेः सनः कित्वम् एवमर्थं क्रियते येन गुणो मा भूत्। चिचीषति इत्यादिषु गुणो मा भूत् इत्येवमर्थम् एकं योगं एकयोगः क्रियते। इकोझल् इत्येकः योगः क्रियते, अनन्तरं हलन्ताच्च इति पृथक् सूत्रं क्रियते। एतेन इकोझल् इत्यस्य सूत्रस्य इदमेकं प्रयोजनं। चिचीषति इत्यत्र गुणो मा भूत् इत्येवमर्थम् इकोझल् इति पृथक् सूत्रं क्रियते इति सूत्रकारः समाधत्ते।
पुनः आक्षेप्ता पुनः आक्षेपति। किमर्थं नाम पृथक् सूत्रं मास्तु। दीर्घारम्भात् अज्जनगमां सनि इति एकं सूत्रं वर्तते। को अर्थः तस्य अज्जनगमां सनि इत्यस्य? मतलब अछन और गम, मतलब जो इन का गम गम आदेश होता है, हाँ। सन परे उनका मतलब अजंत का दीर्घ, अच का दीर्घ होता है। हाँ। जलादि सन परे। हाँ, झलादि सन परे करे। एतेन किं कृतं भवति? अकं म्यूट् क्रियताम्, प्रतिध्वनिः भवति। एतेन पश्यन्तु, सनि परतः सन् प्रत्ययः यतः आर्तधातुकसंज्ञकः तस्मिन् परे अजन्तानां किं प्राप्नोति स्म? गुणः, एवं वा? इगन्तानां गुणः विधीयते सार्वधातुक आर्धधातुकयोः इति सूत्रेण। इगन्तस्य अङ्गस्य गुणो भवति इति उच्यते, एवं वा? इदानीम् अकारान्तः कश्चन अङ्गः अस्ति वा? कश्चित् अङ्गं वर्तते वा अकारान्तम् अङ्गं? धातुः तादृशः अकारान्तः कश्चित् धातुः अस्ति वा? यदि तथा तादृशः कश्चित् धातुः न दृष्टः अस्माभिः अकारान्तः। सर्वे इकारान्ताः ऋकारान्ताः एवं दृष्टाः, एवं वा? एवं स्थिते अजन्तानाम् अङ्गानां दीर्घः विधीयते इति उच्यते। यदि सर्वत्र गुण एव भवति तर्हि दीर्घस्य किं प्रयोजनं, किं स्थानं स्यात्? अप्रयोजकं भवति, एवं वा? यदा इदानीं चिचीषति इति उदाहरणं स्वीकुर्मः। अत्र ची इति ह्रस्व इकारान्तस्य अङ्गस्य सनिपरतः यदि सर्वत्र गुण एव भवति तर्हि अज्जनगमां सनि इति दीर्घः कुत्र प्रवर्तेत? निरवकाशः भवति खलु दीर्घः। अतः निरवकाशः दीर्घः गुणं बाधते। उच्यते दीर्घः भवतु इति अज्जनगमां सनि इति, परन्तु कुत्रापि तस्य अवकाशः नास्ति। सर्वत्र गुणः प्राप्नोति। गुणे कृते तस्य अवकाशः नास्ति, दीर्घस्य अवकाशः नास्ति। अतः दीर्घारम्भात् किं भवति? दीर्घारम्भ सामर्थ्यात् गुणबाधनं भवति। गुणबाधनार्थम् इको झल् इति पृथक् सूत्रं मास्तु इति पुनः आक्षेप्ता आक्षेपति। अज्जनगमां सनि इति दीर्घविधानं व्यर्थं स्यात् यदि सर्वत्र गुणः स्यात्। दीर्घविधान सामर्थ्यात् झलादौ सनि दीर्घः किं बाधते? गुणं बाधते। नार्थः पृथक् सूत्रेण। अवगतं वा? इदानीं पुनः समाधाता इको झल् इति सूत्रम् अवश्यं करणीयं। कुतः इति चेत् कृते दीर्घे भवेत्। कृते भवेत्। भोः, इदानीं चिची इति गुणः क्रियते। एकवारं तावत् ची ची सन् इति स्थिते गुणः केन बाधितः? दीर्घेण बाधितः, दीर्घारम्भात् इति। चिची इति दीर्घे कृते पुनः गुणो न भवति वा? पुनः गुणः प्राप्तुमर्हति वा? ईकारस्य दीर्घे कृते पुनः सार्वधातुकार्धधातुकयोः इति गुणः प्राप्नोति वा? प्राप्नोति। तं कः बाधेत? पुनः प्राप्यमाणं गुणं कः बाधेत? यदि इको झल् इति सूत्रं नास्ति तर्हि चिचीषति इत्यत्र एकवारं गुणः एकवारं दीर्घः इति एवं प्राप्ते युगपत्, तदा युगपत् दीर्घे गुणे च प्राप्ते तत्र गुणम् एकवारं तावत् दीर्घः बाधते। भवतु दीर्घः कृतः, चिची इति दीर्घः कृतः, दीर्घे कृते पुनः गुणः प्राप्नोति सार्वधातुकार्धधातुकयोः इति। पुनः तस्य गुणस्य बाधनं कर्तुं
इको झल् इति सूत्रम् आवश्यकम्, अतः कृते भवेत्। दीर्घे कृते गुणः भवेत्, तं बाधनार्थम् इको झल् इति क्रियते। कृते दीर्घे गुणः प्राप्नोति, तं बाधितुं कित्वं कर्तव्यम् इत्युक्ते इको झल् इति सूत्रं पुनः पठनीयम्। अवगतं वा? इकः कित्वं किमर्थं क्रियते? गुणो मा भूत् इति क्रियते। दीर्घारम्भसामर्थ्यात् गुणबाधनं भवति, न कृते दीर्घे पुनः गुणः प्राप्नोति, तं बाधितुम् इको झल् इति सूत्रम् अवश्यं कर्तव्यम् इति एवं चर्चा चर्चते। एतावत्पर्यन्तम् अवगतं वा? यस, इधर एक परिभाषा है ना, एक बार अंग कार्य करने के बाद दोबारा अंग कार्य नहीं करना चाहिए, ऐसा एक परिभाषा है। सकृद्गतो विप्रतिषेधे यद् बाधितं तद् बाधितमेव इति एका परिभाषा वर्तते। अन्यापि एका परिभाषा वर्तते। का सा? पुनः प्रसंग विज्ञानात् सिद्धम। आपको अगर प्रसंग है फिर प्राप्त होने का, तो अगर वो संभव है तो वो होगा फिर। ऐसा नहीं कि एक बार आपने बाध लिया तो बाध ही लिया। अगर पुनः अवकाश है तो वो फिर आएगा। जो बाधित है वो पुनः उसकी प्रवृत्ति होगी। अच्छा, तो पुनः प्रसंग विज्ञानात् सिद्धम, ये भी एक परिभाषा है। दोनों परिभाषा अनित्य परिभाषा है। दोनों अनित्य परिभाषा है, दोनों ही अनित्य परिभाषा है। तो एवं च इको झल् इति सूत्रम् अवश्यं कर्तव्यं, नो चेत् दीर्घे कृते पुनः गुणः प्राप्नोति इति एवं समाधाता समाधत्ते। पुनः शंकाकर्ता एवं वदति, अनर्थकं तु यदि दीर्घे कृते पुनः गुण एव भवति तर्हि दीर्घस्य किं प्रयोजनं स्यात्? अनर्थकं भवति। एवं वा? निरवकाशः आदौ गुणं बाधते दीर्घः। दीर्घे कृते पुनः यदि गुण एव भवति तर्हि दीर्घविधानम् अनर्थकमेव जातं खलु। दीर्घे कृते पुनः यदि गुणः स्यात् तर्हि दीर्घविधानम् अनर्थकं स्यात्। तस्मात् दीर्घविधिः गुणं बाधते, नित्यं बाधते इत्यर्थः। दीर्घे कृते अन्यं किमपि न स्यात् इत्येवम् अर्थं। तर्हि किं स्यात्? दीर्घे कृते अन्यत् किमपि कार्यं न भवति इति सर्वं बाधते। दीर्घविधिः गुणं बाधते इति नार्थः पृथक् योगेन। पृथक् सूत्रं मास्तु। इको झल् हलन्ताच्च इति पृथक् सूत्रं मास्तु। चिचीषति इत्यत्र एकवारं गुणः प्राप्नोति, तं दीर्घः बाधते। दीर्घे कृते पुनः यदि गुणः प्राप्नोति तर्हि दीर्घविधिः अनर्थकः भवति इति कारणेन दीर्घविधानं किं बाधते? गुणं सर्वदा बाधते इति कृत्वा तत्र अनर्थकं तु तेन दीर्घविधानसामर्थ्यात् गुणविधिर्न भवति, अतः पृथक् सूत्रं मास्तु इति आक्षेप्ता। अवगतं वा? मतलब एक कंक्लूशन, इको झल् और हलन्ताच्च दोनों सूत्र पृथक सूत्र नहीं होना चाहिए, एक ही सूत्र कर लीजिए। हलन्ताच्च सूत्र के लिए तो इक की आवश्यकता है और झल का भी आवश्यकता है, झल इस शब्द का भी आवश्यकता है। तो आप उस सूत्र में कर लीजिए, अलग सूत्र पढ़ने की कोई जरूरत नहीं है। इको झल सूत्र के करने से जो आप इष्ट सिद्धि मना रहे हैं, चिचीषति लुलूषति इति, तो इसकी कोई जरूरत नहीं है। ये शब्द तो दूसरे भी तरीके से सिद्ध हो सकते हैं। दीर्घ विधि से यहाँ गुण को हम बांध सकते हैं। एवं अनर्थकं स्यात्, यदि दीर्घे कृते पुनः यदि गुण एव भवति तर्हि दीर्घविधिः अनर्थकः भवति। अनर्थके सति सर्वं बाधते, किमपि सूत्रं निरर्थकं न स्यात्। अतः मंडनवादी किं वदति? द्विसूत्रवादी सः किं वदति? ह्रस्वार्थं दीर्घाणां तु प्रसज्यते। इदं सूत्रं यदस्ति दीर्घविधानं,
दीर्घविधानं कस्य अस्ति? ह्रस्वाणां दीर्घे प्रयोजनमस्ति, एवं वा? ह्रस्वाणां दीर्घविधानसामर्थ्यात् गुणो न स्यात्, परन्तु ये पुनः दीर्घाः धातवः लू ऊ प्रभृतयः तेषां सनि दीर्घविधानम् अप्रयोजकम्, अतः तत्र गुणः प्राप्नोति। तस्मात् लुलूषति इत्यादि सिद्ध्यर्थम् इकोझल् इति पृथक् सूत्रम् अवश्यं कर्तव्यम्। अवगतं वा? इदानीं द्विविधाः धातवः। हाँ, ये जो मंडनवादी का जो आर्ग्यूमेंट है वो फिर से बता सकते। हाँ, द्विविधाः धातवः, ह्रस्वान्ताः दीर्घान्ताः इति। ह्रस्वान्तानां दीर्घविधानसामर्थ्यात् गुणविधानं न भवति, एवम् अङ्गीकर्तुं शक्यते। गुणविधानात् क्षम्यतां दीर्घविधानात् गुणः पुनः न भवति इति वक्तुं शक्यते, अङ्गीकर्तुं शक्नुमः। परन्तु ये धातवः दीर्घाः एव पठिताः, लू इति धातुः, अस्य लू इति दीर्घान्तस्य दीर्घविधाने किमपि प्रयोजनमस्ति वा? धातुः स्वयं दीर्घः अस्ति। अज्झनगमां सनि इति दीर्घस्य दीर्घविधाने किमपि प्रयोजनमस्ति वा? नास्ति। नास्ति। अतः तत्र तु गुण एव प्राप्नोति। दीर्घान्तानां तावत् गुणः भवति। ह्रस्वान्तेषु तावत् चि इति धातुः, ची इति धातुः यदा इकारान्तः ह्रस्वान्तः तत्र तु दीर्घेण प्रयोजनमस्ति, गुणबाधनं क्रियते दीर्घेण। परन्तु ये धातवः स्वयं दीर्घान्ताः तेषां तावत् दीर्घस्य दीर्घविधाने किमपि प्रयोजनं नास्ति इति कृत्वा तत्सूत्रं न गच्छति एव। लू इति धातुः दीर्घान्तः, अज्झनगमां सनि किमर्थं गच्छेत् तत्र? अतः तत्र गुण एव भवेत्। लू इत्यस्य तावत्, लू इति धातोः पू इति धातोस्तावत् गुण एव प्राप्नोति। संबाधनार्थं किं कर्तव्यम्? इकोझल् इति तत्र क्षम्यतां, तत्र गुणबाधनार्थम् इकोझल् इति पृथक् सूत्रं कर्तव्यम्। अवगतं वा? ये जो अनर्थक विधि है, अनर्थकम तो जो खंडनवादी कह रहा है, दीर्घ विधान जो है सर्वथा निरर्थक हो जाएगा। आप ह्रस्व को दीर्घ करने के बाद भी आप गुण ही करेंगे तो दीर्घ करना तो है व्यर्थ ही हो गया, तो निरर्थक जो होगा वो सभी विधियों को बाधेगा। तो ये कहकर जो दीर्घ विधान सामर्थ्य है उससे आप गुण को रोक सकते हैं। चिचीषति इत्यादि सिद्धि के लिए आप इकोझल सूत्र अलग से ना करिए, ये कह दिया उन्होंने एक सूत्रवादी ने। परंतु जो मंडनवादी है, जो दो सूत्र को रख रहा है, इकोझल इस सूत्र को आवश्यक मान रहा है, वो ये कहता है कि चलिए आप तो जो धातुएं हैं उनको आप दीर्घ करने से तो लाभ तो दिखता है, ये प्रयोजन है ह्रस्वांतों को दीर्घ में बदलना, परंतु जो धातु स्वयं ही दीर्घ है उसको तो दीर्घ करने का कोई प्रयोजन नहीं है। तो अज्झनगमां सनि देखेगा कि धातु स्वयं दीर्घ है, यहाँ मेरा कोई प्रयोजन नहीं है, तो ये कहकर क्या करेगा, वहां पर प्रवृत्ति नहीं होगा। अज्झनगमां सनि लू पू इत्यादि धातुओं में प्रवृत्ति नहीं होगा, उसकी प्रवृत्ति ना होने के कारण यहाँ पर गुण होने लग जाएगा। लू को गुण करने लगेगा सार्वधातुक अर्धधातुकयोः, तो उसको बांधने के लिए इकोझल, इसको तो हमें अवश्य पढ़ना है। तो इस कारण ह्रस्वान्तानां ह्रस्वार्थं तो तत्स्यात् दीर्घ विधानं, दीर्घाणां तु गुणः प्रसज्यते। अतः पृथक् सूत्रम् अवश्यं कर्तव्यम् इति सूत्रकारः वदति। सामर्थ्याद्धिपुनर्भाव्यम्, नहीं, ऐसा नहीं है। दीर्घांत धातुओं को पुनः दीर्घ हो सकता है, क्यों? कोई अन्य विधि ना हो इसके लिए। अरे ऐसा क्या है? तो एक उदाहरण दर्शाते। दीर्घाणामपि पुनः दीर्घः भवति, किमर्थम् इति चेत् अन्य कार्यबाधनार्थम्, अन्य कार्यं यथा न स्यात्, अन्यानि कार्याणि अथवा विकारान्तराणि यथा न स्यात् इत्येवम् अर्थं क्वचित् तस्यैव
दीर्घस्यैव दीर्घादेशः दृष्टः। यथा मोराजि समः क्वौ इति एकं सूत्रं वर्तते। द्वि प्रत्यये परे क्वौ परे राजिपरे समः सम् इति उपसर्गस्य मकारस्य मकारादेशः एव भवति इति सूत्रम्। समो मकारस्य मकारः विधीयते। अरे समो मकारः मकारः अस्ति एव खलु, किमर्थं मकारस्य मकारः विधीयते इति चेत् विकारान्तरं मा भूत् इति, तस्य अनुस्वारादिकं मा भूत् इति। एवम् अत्रापि दीर्घाणामपि पुनः दीर्घः विधीयते। किमर्थं? विकारान्तरं मा भूत् इत्येवमर्थम्। अवगतं वा? लू इति ऊकारान्तः धातुः वर्तते। अस्य लू इति ऊकारान्तस्य दीर्घान्तस्य पुनः दीर्घो भवति। किमर्थं दीर्घस्य पुनः दीर्घः इति चेत् विकारान्तरं मा भूत् इत्येवमर्थम्। तेन चिकीर्षति इत्यत्र दीर्घविधानेन यथा गुणः बाध्यते, एवं लुलूषति इत्यत्रापि दीर्घस्यैव पुनः दीर्घविधानं कुर्मः। तेन दीर्घस्य दीर्घे कृते विकारान्तरो न भवति, विकारान्तरं न प्राप्नोति। अयं दीर्घः विकारान्तरं न प्राप्नोति, नाम गुणो न भवति। अस्य ऊकारः ऊकारान्त एव भवति, न तु ओकारान्तो भवति। एवं अन्यत्रापि अस्ति वा इति चेत् तमेकं दर्शयति। मोराजि समः क्वौ इत्यत्र सम् इति उपसर्गस्य मकारस्य मकारः एव विधीयते। किमर्थम् इति चेत् अन्ये विकाराः न प्राप्नुयुः। अनुस्वारम् इत्यादि अनुस्वरविधानं मकारस्य न स्यात्। मकारः मकारः एव तिष्ठतु इति समो मकारस्य मकारविधानं किं ज्ञापयति अथवा किं वा करोति इति चेत् विकारान्तरबाधनार्थम् अस्मिन् शास्त्रे तस्य स एव आदेशः क्रियते। अयं तत्रापि दृष्टः। अभ्यासे ये वर्गप्रथमाः ये सन्ति, वर्गतृतीयाः ये सन्ति, तेषां ते एव आदेशाः भवन्ति। प्रकृतिजशां प्रकृतिजशः, प्रकृतिचरां प्रकृतिचरः इति कृत्वा तत्र पकारस्य पकार एव आदेशो भवति। अभ्यासे चर्चा इति सूत्रेण। अवगतं वा? पकारस्य इत्युक्ते दीर्घस्य दीर्घ एव आदेशः। किमर्थम् इति चेत् गुणबाधनार्थं दीर्घस्य दीर्घ एव आदेशो भवति। तेन मास्तु पृथक् सूत्रं मास्तु, एकमेव सूत्रमस्तु। इकोझल् हलन्तात् इति एकमेव सूत्रं भवतु। सामर्थ्याद्धि पुनर्भाव्यं। सामर्थ्यात् दीर्घस्य दीर्घविधान सामर्थ्यात् किं न भवति? विकारान्तरं न भवति। अवगतं वा? अरे यदि एवं यदि भवति, सामर्थ्यात् यदि दीर्घस्य दीर्घविधान सामर्थ्यात् विकारान्तरं न भवति इति यदि अस्ति, तर्हि बहुत्र दोषः भवति। कुत्र? यथैव दीर्घः गुणं बाधते, एवं सामर्थ्यात् रीदित्वम् अपि बाधेत। उदाहरणार्थं कृ इति धातोः दीर्घः क्रियते, अज्जनकमांसने इति। अयं सन् प्रत्ययः, तस्मिन् परे डुक्रीकरणे इति धातोः ऋकारस्य दीर्घः विधेयते कृ इति। यदि दीर्घस्य दीर्घविधानं किमर्थं? विकारान्तरबाधनार्थम् इति उच्यते खलु। एवं वा? अज्जनकमांसनि इति दीर्घविधानं किं करोति? अन्यद्विकारं न भवतु इत्येवं करोति इत्युक्तम्। यद्येवं तर्हि कृ इति दीर्घे कृते तस्य ऋकारस्य रीद इद्धातोः इति इकारादेशः न स्यात्।
विकारान्तरः खलु इकारः। इष्यते रूपं चिकीर्षति इति, परन्तु एकवारं मध्यनगमांसनि इति यदि दीर्घः भवति तदनन्तरम् अन्यत् विकारं न भवति इति यदि भवान् सामर्थ्यं वर्णयति दीर्घस्य, तर्हि दीर्घे कृते कृ इति दीर्घे कृते अन्यत् विकारः नाम इकारादेशः न स्यात्। ऋद इद्धातोः इति सूत्रं न प्रवर्तेत। बाध्यसामान्यचिन्तायां बाधकः सर्वान् बाध्यान् बाधेत इति सामर्थ्यात् पुनः दीर्घ इति दोषः। बाध्यविशेषचिन्ता बाध्यसामान्यचिन्ता इति वर्तते। अपवादसूत्रेषु बाध्यबाधकभावः चर्च्यते, एवं वा? अपवादसूत्रं सामान्यसूत्रं बाधते, एवमस्ति वा? येन नाप्राप्ते यो विधिरारभ्यते स तस्य बाधको भवति इति अपवादस्य लक्षणं वर्तते। यस्य अवश्यप्राप्तौ यः विधिः अवश्यं प्राप्नोति तस्य अवश्यप्राप्तिदशायां यदि अन्यत् सूत्रं विधीयते तत् अन्यत् विधान अन्यत् विशेषसूत्रं तत् सामान्यसूत्रम् अवश्यप्राप्तिसूत्रं बाधते इति नियमः वर्तते। इत्युक्ते येन नाप्राप्ते यो विधिरारभ्यते स तस्य बाधको भवति इति नियमेन तावत् गुणस्य अवश्यप्राप्तिदशायां दीर्घः विधीयते इत्येवमस्ति, एवं वा? इदानीं कृ सन् इति स्थिते कृ सन् इत्यत्र अस्मिन् दशायां किं किं प्राप्नोति? दीर्घ होने के बाद ऋतः धातुः, दीर्घः अपि प्राप्नोति गुणोऽपि प्राप्नोति, एवं वा? अस्मिन् दशायां ह्रस्वान्तः कृ सन् इति प्रत्ययः परे, सन् प्रत्यये परे कृ इत्यस्य इदानीं दीर्घः अपि प्राप्नोति गुणः अपि प्राप्नोति। इदानीं गुणं बाधित्वा दीर्घः कृतः अत्र कृ स इति स्थितिः। कृ स इति स्थितिः किमर्थं दीर्घः कृतः इति चेत् विकार अन्यत् विकारः न स्यात् इत्येवं कृतः, एवं वा? दीर्घः गुणं बाधते इति। परन्तु सामर्थ्यं यदि भवान् मन्यते दीर्घविधानसामर्थ्यात् अन्यत् विकारान्तरं न भवति इति, तर्हि दीर्घे कृते अनन्तरमपि किं न स्यात्? विकारान्तरं न स्यात्। किर् इति इकारादेशो न स्यात्। यदि बाध्यसामान्यचिन्तायां गुणे प्राप्ते दीर्घारम्भः गुणमेव बाधते इति नियमः नास्ति। यद्यत् प्राप्नोति तत् सर्वं बाधते इति नियमः स्यात् बाध्यसामान्यचिन्तायां। बाध्यसामान्यचिन्ता बाध्यविशेषचिन्ता इति तत्र चिन्तनद्वयं वर्तते। अपवादसूत्रमिदस्ति तत् तस्मिन् प्रसङ्गे प्राप्तस्य सामान्यसूत्रस्य एव अपवादसूत्रं भवति, अथवा अस्मिन् विषये उक्तस्य सामान्यसूत्रस्य अपवादसूत्रं भवति इति बाध्यविशेषचिन्ता। तथा न अस्मिन् विषये प्राप्तस्य अन्यस्मिन् विषये प्राप्तस्य च सर्वस्य बाधकं भवति इति यस्मिन् विषये सामान्यसूत्रं वर्तते तस्मिन्नेव यदि विशेषसूत्रस्य विधानमस्ति तर्हि तद् बाध्यविशेषचिन्ता तमेव सामान्यसूत्रं बाधते अपवादसूत्रम् इति बाध्यविशेषचिन्तायां। बाध्यसामान्यचिन्तायां कथं भवति? अपवादसूत्रं यस्मिन् प्रवर्तते अथवा यस्मिन् प्रसङ्गे प्रवर्तते तस्मिन् सूत्रे यद्यत् प्राप्नोति सर्वं बाधते इति बाध्यसामान्यचिन्ता इति वर्तते। बाध्यविशेषचिन्ता में हृदय धातु फिर से आ सकता है। हाँ, नहीं ऐसा है। बाध्य विशेष चिंता का मतलब क्या है? जिस प्रसंग में या जिस परिस्थिति में विशेष सूत्र का विधान किया गया है
या जिसकी अवश्य प्राप्ति में जिस अपवाद सूत्र का विधान किया गया है, हाँ, उस विषय को ही ये बाध्य विशेष चिंता में ये सूत्र अपवाद होगा। जैसे उदाहरण में कृ धातु को यहाँ पर गुण की प्राप्ति थी, गुण प्राप्त हो रहा था कृ को, तन प्रत्यय के परे रहते कृ धातु का जो इगंत अंग है इसको गुण होने लगा था, तो ये गुण के अवश्य प्राप्ति में दीर्घ का विधान किया गया है ना। तो ये दीर्घ विधान जो है ये केवल गुण को ही बाधेगा, क्योंकि ये गुण के विषय में किया हुआ दीर्घ है, तो ये केवल गुण को ही बाधेगा, दूसरों को नहीं बाधेगा। ऐसा करेंगे तो ये बाध्य विशेष चिंता हाँ, ऐसा नहीं है, ये जो भी प्राप्त होगा सबको बाधेगा। ये जो दीर्घ विधान जो है वो सभी विकारांतर ना हो, कोई विकार इसके ना हो, इस कारण हम इसको कर रहे हैं। दीर्घ विधि जो है ये सभी विधियों को बांधने के लिए किया हुआ है। तो ऐसा अगर सोचेंगे तो न केवल ये गुण को बाधेगा, उसके बाद होने वाला जो इकारादेश उसको भी बांध लेगा। ये बाध्य सामान्य चिंता। हाँ, ये बाध्य सामान्य चिंता है। तो बाध्य सामान्य चिंतायां बाधकः सर्वान् बाध्यान् बाधेत इति सामर्थ्यात् पुनः दीर्घः इति भवान् यद् वदति तत्र दोषः एव अस्ति। अतः ईर्षति इति रूपं न स्यात्। दीर्घाणां पुनः दीर्घविधानेन गुणबाधनं करिष्यामि इति यदि भवान् वदति तर्हि विकारान्तरं न भवति इति अर्थः तस्य दीर्घस्य। तस्मिन् सति चिकीर्षति इति इकारादेशः न स्यात्, ऋत धातोः इति सूत्रं न स्यात्, इदं सूत्रं न प्रवर्तेत। अतः पृथक् सूत्रमेव कर्तव्यम् इति। अवगतं वा? रीदित्वं दीर्घसंशयं मण्डन एकसूत्रवादी किं वदति? नास्तु नास्ति, तथा नास्ति। दीर्घसंशयः, दीर्घः संशयः यस्य, संशयो नाम निमित्तं, दीर्घः संशयः यस्य, दीर्घः निमित्तं यस्य दीर्घसंशयः कः? रीदित्वं। ऋकारस्य यः इदित्करणं वर्तते ततु दीर्घनिमित्तमेव वर्तते। यं विधिं प्रति उपदेशः अनर्थकः स विधिः बाध्यते, यस्य तु विधेः निमित्तमेव न असौ बाध्यते। अर्थात् बाध्य विशेष चिंताम् आश्रित्य समाधानं वक्ति। अयं दीर्घः गुणस्य बाधकः भवति, रीदित्वस्य बाधको न भवति इति वदति। अवगतं वा? यं विधिं प्रति उपदेशः अनर्थकः। इदानीं गुणे अवश्ये प्राप्ते दीर्घविधिः विधीयते। इदानीं दीर्घविधिः अनर्थकः जातः यदि सर्वत्र गुण एव भवति चेत्। एवं वा? गुणं प्रति दीर्घविधिः अनर्थकः, अतः स दीर्घविधिः तं बाधते। कं? गुणं बाधते, यस्य तु विधेः निमित्तमेव। अस्य दीर्घस्य विधानानन्तरं तं दीर्घम् आश्रित्य अथवा दीर्घं निमित्तीकृत्य यदि इकारादेशः प्रवर्तते तं कथं बाधेत? अतः दीर्घविधानं तावत् गुणं बाधते न तु दीर्घम् इति कृत्वा बाध्यविशेषचिन्ताम् आश्रित्य एकसूत्रवादी किं वदति? दीर्घः तावत् दोषाय न भवति। दीर्घस्य दीर्घविधाने न कश्चित् दोषः, अतः रीदित्वं तु तावत् दीर्घसंशयमस्ति, दीर्घनिमित्तमेव रीदित्वम्, अतः तत्र क्लेशः न इति वदति। ऋकारस्य दीर्घः रीदित्वस्य निमित्तमेव, अतः दीर्घः न रीदित्वं बाधते। अवगतं वा? यदि दीर्घसंशयम् इति यदि भवान् वदति, नाम रीदित्वं दीर्घसंशयम् इति यदि भवान् वदति, तर्हि
ये धातवः दीर्घाः एव सन्ति तेषां का गतिः? तृप्लवनसन्तरणयोः इति दीर्घान्तः धातुः, तस्य दीर्घस्य ऋ इति दीर्घस्य पुनः दीर्घविधानं भवान् करोति अज्जनगमांसनि इति सूत्रेण। दीर्घस्य दीर्घविधानं किमर्थं करोति? गुणबाधनार्थं करोमि इति भवान् वदति। दीर्घस्य दीर्घविधाने तावत् अत्र पश्यन्तु, तृ इति धातोः सन् प्रत्यये परे ऋत इद्धातोः इति इकारादेशोऽपि प्राप्नोति, तेनैव सह गुणः अपि प्राप्नोति सन् प्रत्यये परे। तितीर्षति इति रूपं। तितीर्षति इत्यत्र तृ धातोः सन् प्रत्यये परे गुणः अपि प्राप्नोति, रीतित्वम् अपि प्राप्नोति। उभयोः प्राप्तयोः किं करोति? अज्जनगमांसने इति दीर्घस्य दीर्घविधानं क्रियते। दीर्घस्य दीर्घविधानेन किं किं बाध्यते? इदानीं गुणः अपि बाध्यते, ऋत इद्धातोः इति इत्थमपि बाध्यते। एवं वा? हरि ओं, श्रूयते वा? आम्। तृप्लवनसन्तरणयोः इति धातुर्यदि सः दीर्घान्त एव पठितः, तस्य दीर्घस्य दीर्घकरणस्य किं प्रयोजनं स्यात्? विकारान्तरं मा भूत् इत्येव। विकारान्तरमत्र किं किं प्राप्नोति? ये ह्रस्वान्तः धातुः तत्र दीर्घकरणस्य दीर्घसंशयं रीतित्वम् इति वक्तुं शक्यते, परन्तु यः धातुः स्वयं दीर्घः दीर्घान्तः तत्र तु दीर्घसंशयं रीतित्वम् इति वक्तुं नास्ति। अनेन सूत्रेण अज्जनगमांसनि इति दीर्घे कृते तदनन्तरं प्राप्नोति ईरीतित्वं, ऋत इद्धातोः इति अनन्तरं प्राप्नोति इति नास्ति। अत्र तु तावत् पूर्वमेव प्रवर्तते। एवं वा? रीतित्वं तावत् आदौ एव प्रवर्तते, तं गुणः बाधते, गुणं पुनः दीर्घविधानं बाधते, एवं च कृत्वा पुनः रीतित्वं न स्यात्। तेन तितीर्षति इति रूपं न स्यात्। किं कर्तव्यम् इदानीम्? अतः उच्यते दीर्घाणां नाकृते दीर्घे इति एकं सूत्रं। पुनः आक्षेप्ता वदति एकसूत्रमेव वस्तु नास्ति तथा। एकसूत्रवादी किं करोति? ऋकारस्य गुणे प्राप्ते दीर्घवचनं तं बाधते, न पुनः इत्थम्। इत्युक्ते यतः येन नाप्राप्ते यो विधिरारभ्यते स तस्य बाधको भवति इति न्यायेन गुणे अवश्ये प्राप्ते दीर्घः विधीयते, इत्वे तु पुनः प्राप्ते च अप्राप्ते च इति दीर्घः गुणं बाधते न इत्थम्। तस्मात् नार्थः पृथक् सूत्रकरणेन इति। यत्र यत्र अज्जनगमांसनि इति सूत्रं गच्छति तत्र तत्र सर्वत्र किं किं गच्छति? तत्र पूर्वभावित्वेन सार्वधातुकार्धधातुकयोः इति सूत्रं तिष्ठति। एवं वा? आम्। यत्र यत्र अज्जनगमांसनि इति सूत्रं प्रवर्तते तस्य पूर्वभावित्वेन सर्वत्र सार्वधातुकार्धधातुकयोः इति सूत्रम् अवश्यं तिष्ठति। अस्ति वा एवम्? परन्तु यत्र यत्र अज्जनगमांसनि इति सूत्रं गच्छति तत्र तत्र सर्वत्र ऋत इद्धातोः इति सूत्रं गच्छति वा? उदाहरणार्थं चिचीषति, अत्र ऋत इद्धातोः इति सूत्रमस्ति वा? नहीं, ऋत धातु के लिए कितनी आगे चाहिए ना? हाँ, ऋकारांत चाहिए, दीर्घ ऋकारांत। हाँ, इत्युक्ते अज्जनगमांसनि इति सूत्रं तावत् यत्र यत्र गच्छति तत्र तत्र सर्वत्र सार्वधातुकार्धधातुकयोः इति सूत्रं पूर्वमेव उपस्थितं भवति। इत्युक्ते सार्वधातुकार्धधातुकयोः इत्यस्य सूत्रस्य अवश्यप्राप्तौ अज्जनगमांसनि इति सूत्रं विधीयते। एवं वा?
ऋत इद्धातोः इत्यस्मिन् सूत्रविषये तावत् प्राप्ते च अप्राप्ते च विधीयते अज्जनकमांसनि इति सूत्रम्। अज्जनकमांसनि इति सूत्रं ऋकारान्तेषु यत्र यत्र गच्छति तत्र ऋत इद्धातोः इति सूत्रम् उपस्थितमस्ति। ऋकारान्तविषये उपस्थितं भवति, एवं वा? अज्जनकमांसनि इति सूत्रं बहुत्र गच्छति, कुत्र कुत्र चिचीषति इत्यत्र गच्छति, लुलूषते इत्यत्र गच्छति, चिकीर्षति इत्यत्रापि गच्छति, तितीर्षति इत्यत्रापि गच्छति, एवमस्ति वा? अज्जनकमांसनि। इदानीम् अत्र पश्यन्तु, ची इति धातुः ह्रस्व इकारान्तः। अत्र ऋत इद्धातोः इति सूत्रमस्ति वा? नास्ति। तस्य प्रसङ्गः अस्ति वा? नास्ति। इत्युक्ते अज्जनकमांसनि इति सूत्रं ऋत इद्धातोः इत्यस्य अवश्यप्राप्तिदशायां विधीयते इति वक्तुं शक्यते वा अत्र? न शक्यते। न शक्यते, परन्तु गुणस्य अवश्यप्राप्तिदशायां विधीयते इति वक्तुं शक्यते, एवं वा? यदि इदं सूत्रं नास्ति, किम् अज्जनकमांसनि इति सूत्रं नास्ति, चिची सन् अस्यां दशायां ऋत इद्धातोः इति सूत्रं प्रवर्तते वा? ऋत इद्धातोः सूत्रं न प्रवर्तते। गुणः प्रवर्तते वा? गुणः प्रवर्तते। अन्यत्र गच्छामः। लुलूषति। लुलूषति इत्यत्र लू इति ऊकारान्तः धातुः, अत्र ऋत इद्धातोः इति प्रवर्तते वा? न प्रवर्तते। गुणः प्रवर्तते वा? गुणः प्रवर्तते। इत्युक्ते ची इत्यत्रापि गुणप्राप्तिदशायां दीर्घः, लू इति गुणे प्राप्ते दीर्घः, एवं वा? येषु स्थानेषु ऋत इद्धातोः इत्यस्य अप्राप्तौ दीर्घः, एवं वा? एवमेव तितीर्षति इत्यत्र तृ इति धातुः, अत्र किं किं प्राप्नोति? ऋत इद्धातोः इत्यपि प्राप्नोति, गुणः अपि प्राप्नोति, एवम् उभयप्राप्तौ किं भवति? अज्जनकमांसनि इति दीर्घः विधीयते, एवं वा? ऋकारान्तविषये एव ऋत इद्धातोः इत्युक्ते अज्जनकमांसनि इति सूत्रं यत्र यत्र गच्छति तत्र सर्वत्र गुणः पूर्वम् उपस्थितं भवति, एवं वा? परन्तु सर्वत्र ऋत इद्धातोः इति सूत्रम् उपस्थितं न भवति, ऋकारान्तेषु उपस्थितं भवति, अनृकारान्तेषु उपस्थितं न भवति, एवं वा? अज्जनकमांसनि इति सूत्रं येन नाप्राप्तिन्यायेन यस्य अवश्यप्राप्तौ, येन न अप्राप्ते इत्युक्ते यस्य अवश्यप्राप्ते यो विधिरारभ्यते स तस्यैव बाधको भवति। इत्युक्ते गुणस्य अवश्यप्राप्तिदशायां दीर्घः विधीयते, अतः गुणमेव बाधते। दीर्घस्य तावत् नाम ऋत इद्धातोः इत्यस्य विषये तावत् प्राप्ते च अप्राप्ते च अज्जनकमांसनि इति सूत्रं विधीयते। अतः अज्जनकमांसनि इति सूत्रं तं ऋत इद्धातोः इति सूत्रं न बाधते। अवगतं वा? इत्युक्ते अत्रापि सामान्यविशेषचिन्तायां समाधानं, बाध्यसामान्यचिन्तां, क्षम्यतां, बाध्यसामान्यचिन्तायाम् आक्षेपः, बाध्यविशेषचिन्तायां समाधानम्। अवगतं वा? एतेन दीर्घाणां नाकृते दीर्घे, दीर्घाणां च नाकृते दीर्घे अज्जनकमांसनि इति दीर्घविधानं गुणमेव बाधते, न तु रेदित्वम् इति। अवगतं वा? तर्हि अस्य सूत्रस्य किमपि प्रयोजनं नास्ति इति अवगतम् एतावत् पर्यन्तम्।
इकोझल् इति सूत्रं विना अपि चिचीषति, लुलूषति, चिकीर्षति, तितीर्षति इति एतानि साधयितुं शक्नुमः। इकोझल् इति सूत्रं नापेक्षितम् इति वक्तुं शक्यते। एवं वा? अतः सूत्रस्य आवश्यकता नास्ति चिचीषति इत्यादि सिद्ध्यर्थम् इति स्थितम्। अतः सूत्रकारः अथवा पृथक् सूत्रवादी एकम् उदाहरणं चिन्तयति। किमिति? ज्ञा इति धातोः णिच् प्रत्ययम् इति कुर्मः। ज्ञा अवबोधने इत्यस्मात् णिच् प्रत्ययः भवति। तस्य ज्ञपमिच्च इति सूत्रेण ज्ञा इत्यस्य मित्संज्ञा अपि वर्तते। ज्ञा इति धातोः णिच् अत्यह्रीलीविरीक्ष्मायातां पुग्णौ इति सूत्रेण पुगागमः ज्ञापि इति धातुः। एवं वा? मित्संज्ञा अस्ति इति कारणेन उपधायाः ह्रस्वो भवति। मितां ह्रस्वः ज्ञपि इति धातुः। इदानीं निजन्तात् सन् प्रत्ययः, णिच् प्रत्ययाः सनाद्यन्तः अतः धातुसंज्ञा जपि इत्यस्य। ज्ञपि इत्यस्य धातुसंज्ञायाम् अस्मात् सन् इच्छार्थकः सन्। ज्ञपि सन् इति स्थिते सनीवन्तर्तभ्रजदम्भश्रस्वयोर्नु भरज्ञपि सनाम् इति एकं सूत्रं वर्तते। तत्र ज्ञपि सनाम् इति उक्तम्। इति पक्षे इडागमो भवति इति उच्यते। सनि परतः एतेषां वा इडागमः इति। अवगतं वा? वा इडागमः। सनि परतः इव इव अन्तर्ध एवं तत्र धातवः अङ्गानि सन्ति। इवन्तर्धभ्रश्च दम्भुश्रीस्पृयोर्नु भरज्ञपि सन् एतेषाम् अङ्गानां विकल्पेन इडागमो भवति सनि परतः इति सूत्रम्। एतेन यस्मिन् पक्षे इडागमः नास्ति, इडभावः पक्षे इडभावः, तेन ज्ञप् धातुः णिच् तदनन्तरं सन् एवमेव अस्ति। ज्ञपि सन्। इदानीं सन्नन्तस्य द्विर्वचनं ज्ञप् ई सन्। आप ज्ञप् रिधाम् ईत् इति एकं सूत्रं वर्तते। आज्ञप् रिधामि इति। तत् किं वदति? सनि परतः ज्ञपधातोः अकारस्य ईकारादेशो भवति इति सूत्रम्। अष्टाध्यायी वर्तते वा? अभ्यासप्रकरणम् उद्घाटयन्तु। सप्तमाध्यायस्य चतुर्थपादे इदं सूत्रम्। आप ज्ञप् रुधाम् ईत्। लब्धं वा? आप ज्ञप् रुधाम् ईत्। अन्ते नाम अन्ते इत्युक्ते अभ्यासप्रकरणम् अन्तिमं प्रकरणं। प्रायेण 60 तस्मात् ऊर्ध्वं पश्यन्तु। 7455 तत्र अच इस् इति अनुवर्तते। सनि मी माघु रभ लभ शक पद पदाम् अच इस् तदनन्तरम् इदं सूत्रम्। एवं वा? उपरितने सूत्रे तावत् सनि इति अनुवर्तते, अचः इति अनुवर्तते, इस् इति च अनुवर्तते। इस् इति अग्रे गच्छति। अस्मिन् सूत्रे ईत् इति आदेशः। आप ज्ञप् रुधाम् ईत्। कस्य ईत् आदेशः भवति? अचः। एतेषाम् अङ्गानाम् आप ज्ञप् ऋध् ज्ञपि ऋध् एतेषाम् अङ्गानाम् ईकारादेशो भवति अचः। अचः स्थाने ईकारादेशः भवति। सनि परतः ज्ञपि इत्यस्य अचः स्थाने किं भवति? ईकारादेशो भवति इति उच्यते। अकारः अस्ति ज्ञप् इत्यत्र, ज्ञा इत्यत्र अकारः, तस्य ईकारादेशः भवति। ज्ञीप् ई सन् इति स्थितिः। अवगतं वा? तदनन्तरम् अत्र लोपोऽभ्यासस्य इति सूत्रं तत्रैव। अत्र लोपोऽभ्यासस्य 58 तेन अभ्यासस्य लोपो भवति। तेन ज्ञीप् ई सन् इति स्थितिः। अवगतं वा?
इदानीम् अस्मिन् सन् प्रत्यये परे किं किमस्ति? अत्र इकारस्य गुणः अपि प्राप्नोति। निच् प्रत्ययस्य इकारः अयम्, इडागमः न। सन् प्रत्यये परे निच् इति इकारस्य गुणः अपि प्राप्नोति, अध्यनगमांसनि इति दीर्घः अपि प्राप्नोति, नेरनिटि इति निलोपः अपि प्राप्नोति। अस्ति वा? ये एक बार दोबारा बोलेंगे? सन् प्रत्यये परे अस्य निच् प्रत्ययस्य इकारस्य गुणः अपि प्राप्नोति। तेनैव सह दीर्घः अपि प्राप्नोति, अध्यनगमांसनि इति। एतेनैव सह निलोपः अपि प्राप्नोति, नेरनिटि इति। अनिडादौ अर्धातुके नेः लोपः स्यात् इति। नेरनिटि इति लोपे जाते ज्ञीप्स इति धातुः, ज्ञीप्स इति सनन्तः, तस्मात् ज्ञीप्सति इति रूपम्। इदानीं यदि इदं सूत्रं सन्नन्तः अथवा निजन्तविषये तावत् यत्र यत्र निजन्तेषु नेरनिटि इति अवश्यप्राप्ते अध्यनगमांसनि इति, एवं वा? निजन्तानां विषये निजन्तात् यदा सन्प्रत्ययः विधीयते, यथा अत्र कृतः ज्ञपि इति निजन्तात् धातोः सन्प्रत्ययः विधीयते, तत्र सर्वत्र किम् अवश्यं तिष्ठति? नेरनिटि इति अवश्ये प्राप्ते दीर्घारम्भः, एवं वा? अवश्यं वा? निजन्तेभ्यः यदि धातुः निजन्तः, तेभ्यः यदा सन्प्रत्ययः विधीयते, तस्मिन् विषये तावत् तादृश निजन्तेभ्यः विधीयमानः सन् यदा भवति, तत्र विषये तावत् सर्वदा निलोपः अपि प्राप्नोति, गुणः अपि प्राप्नोति। अनयोः अवश्यप्राप्तिदशायां यदि दीर्घः विधीयते, स दीर्घः निलोपम् अपि बाधेत, गुणम् अपि बाधेत, एवं वा? एवं वा? प्राप्ति न्याय से आप देखें तो जितने भी निजंत धातुओं से हम सन का विधान करेंगे, निजंत धातुओं से हम सन का विधान करें, तो इस विषय में तो हमेशा आपको निलोप और सार्वधातुक अर्धातुकयोः ये गुण, ये दोनों अवश्य प्राप्त होंगे। दोनों के अवश्य प्राप्ति में विधान किया गया जो दीर्घ है, उन दोनों को ही बांधने लगेगा। तो अब नेरनिटि लोप ना होकर उसको दीर्घ होने लग जाएगा। नी सॉरी ई निच जो इकार है वो दीर्घ होने लगेगा। हम चाहते हैं ज्ञीप सती बनने लगेगा ज्ञीपी सती इति। अतः निलोपम दीर्घः यथा न बाधेत इत्येवम् अर्थम् इकोझल् इति सूत्रं कर्तव्यम्। पश्यामः, निलोपस्तु प्रयोजनम् इति वदति। ज्ञीप् ई सन् इत्येवं स्थिते अस्याम् अवस्थायां युगपत् त्रीणि कार्याणि प्राप्नुवन्ति। एकः गुणः, अपरः दीर्घः, निलोपः तृतीयः। एवं यथा दीर्घः चिचीषति इत्यत्र गुणं बाधते, एवं निलोपम् अपि बाधेत। पुनः बाध्य सामान्य चिन्तायामिदम्। इकोझल् इति सूत्रे सति किं कृतं भवति? चिचीषति इत्यादिषु गुणाभावः इकोझल् इति सूत्रेण भवति। गुणाभावे तत्र अध्यनगमांसनि इति सूत्रं गत्वा चिचीषति इति दीर्घं करिष्यति। तत्र चिचीषति इत्यत्र अध्यनगमांसनि इति सूत्रं चरितार्थं भवति। एकत्र चरितार्थः यदि भवति योगः, तर्हि अन्यं न बाधते। ज्ञीप्सति इत्यत्र निलोपं न बाधते तदा। अवगतं वा?
अज्जनगमांसनीति सूत्रं निलोपं यथा न बाधेत एतदर्थम् इको झल् इति पृथक् सूत्रं करणीयम्। तेन अज्जनगमांसनि इति सूत्रस्य इको झल् इति सूत्रेण गुणे बाधिते तत्र चारितार्थ्यं भवति अथवा चरितार्थता भवति। कस्य? अज्जनगमांसनि इति सूत्रस्य। एकत्र चरितार्थं सूत्रम् अन्यं सूत्रं न बाधते, निलोपं न बाधते। तेन दीप्सति इत्यत्र इष्टसिद्धिर्भवति। अवगतं वा? अज्जनगमांसनि ये सूत्र जो है, अगर इसको हम निरवकाश बनाएंगे, सामर्थ्य से सबको बाधेगा ऐसे आप कहने लगेंगे तो ये दोष होगा। दीप्सति यहाँ पर निलोप को भी बांधने लगेगा। अतः इको झल ये सूत्र करने से हमें क्या मिलेगा? चिचीषति इत्यत्र गुण जो है इको झल के द्वारा बाधित हो जाएगा। तो जब इको झल सूत्र के द्वारा चिचीषति में गुण नहीं हो रहा हो, वहां क्योंकि नेरनिटी का कोई संदर्भ नहीं है, वहां अज्जनगमांसनि सूत्र प्रवृत्त होकर वो चरितार्थ हो जाएगा, चिचीषति ये बनाएगा। तो एकत्र चरितार्थ होने के कारण कोई अबाधित होगा, यानी निलोप जो है वो अबाधित होगा। निलोप अपने अपने स्थान पे होगा, दीर्घ अपने स्थान पे होगा। ये परस्पर बाध्य बाधक भाव प्राप्त नहीं होंगे। अवगतं वा? आम्। निलोपस्तु प्रयोजनम् इति वदति। दीर्घाणानाकृते दीर्घे इति पृष्ठे निलोपस्तु प्रयोजनम्। निलोपः यथा स्यात्, नीप्सति इत्यत्र निलोपः यथा स्यात् इत्येवमर्थम् इदं सूत्रं पृथक् आरम्भणीयम् इति स्थापयति सूत्रकारः। इको झल् इति सूत्रम् अवश्यं कर्तव्यम् इति उपस्थापयति। किमर्थम् इदमुच्यते तदेव वाक्येषु निरूपयति। किमर्थम् इदमुच्यते इत्युक्ते पृथक् सूत्रं किमर्थं करोति? गुणो मा भूत् इति। अज्जनगमांसनीति दीर्घत्वं गुणस्य बाधकं भविष्यति इति चेत् भवति यथैव तर्हि दीर्घत्वं गुणं बाधते तथा निलोपम् अपि बाधेत। तस्मात् दीर्घत्वस्य अवकाशदानाय, दीर्घः अत्र प्रवर्तेत इति अवकाशदानाय कित्वम् इदम् आरभ्यते। तेन चिचीषति इत्यत्र गुणस्य बाधे जाते तत्र दीर्घः प्रवर्तते। चिचीषति इत्यादिषु सावकाशं दीर्घत्वं परत्वात् निलोपेन बाध्यते। दीप्सति। अवगतं वा? एक बार फिर से रिवाइज करना पड़ेगा पर। हाँ, बस इतना ही है। हाँ। अब ये जो दीर्घ है ये सर्वापवाद होने लगा था। ये गुण को भी बाध रहा था, हृदय धातु को बाध रहा था, निलोप को भी बांधने लगा था, सबको बांधने लगा था। निरपवाद हो सर्वापवाद हो गया था। तो उसको सही करने के लिए ये सिर्फ गुण को ही बाधे, निलोप को ना बाधे। निलोप अगर आएगा तो निलोप ही दीर्घ को बाधेगा। तो इस व्यवस्था को सही करने के लिए इको झल सूत्र कर दिया, ताकि ये गुण को बाध लिया इको झल ने तो वहां दीर्घ हो जाएगा। तो चरितार्थ अज्जनगमांसनि दीर्घ जो है वहां पर चरितार्थ हो गया। जब दीर्घ चरितार्थ हो गया तब निलोप जो है वो अपवाद बन जाएगा दीर्घ का। जो निलोप है वो दीर्घ को बाधेगा जब उसका प्रसंग आएगा दीप्सति में। नहीं तो दीर्घ जो था वो सभी को बांधने लगा था, गुण को भी बांध रहा था, निलोप को भी बांध रहा था। चिचीषति इत्यादिषु सावकाशं दीर्घत्वं, चिचीषति इत्यत्र दीर्घः सावकाशः, सावकाशं दीर्घत्वं परत्वात् निलोपेन बाध्यते।
परेण निलोपेन नेरनिटीति निलोपेन अयं दीर्घ एव बाध्यते। दीप्सति इति। पुनः श्लोकं पठामः। इकः कित्वं गुणो मा भूत् दीर्घारम्भात् कृते भवेत् अनर्थकं तु ह्रस्वार्थं दीर्घाणां तु प्रसज्यते सामर्थ्याद्धि पुनर्भाव्यं रीदित्वं दीर्घसंशयं दीर्घाणां नाकृते दीर्घे निलोपस्तु प्रयोजनम् इति। अवगतं वा? एतेन इकोझल् इति सूत्रं परिसमाप्तम्। इकोझल् इति सूत्रम् अवश्यं कर्तव्यं चितीषति इत्यादिषु गुणबाधनार्थम्। एतेन निलोपः सावकाशो भवति, नो चेत् निरवकाशत्वात् दीर्घ एव निलोपं बाध्येत। निलोपस्तु प्रयोजनम् इति समाधत्ते अन्ते। दीर्घारम्भेण सर्वं बाधितुं शक्नुमः, गुणबाधनार्थम् इकोझल् इति सूत्रं नावश्यकम् इति यः वदति तं प्रत्ययः निलोपस्तु प्रयोजनम्। निलोपस्य कृते तावत् अवकाशदानार्थम् इकोझल् इति सूत्रम् अवश्यं कर्तव्यम्। अस्तु। हलन्ताच्च इति सूत्रम्। हलन्तात् अत्र का विभक्तिः? पंचमी विभक्तिः। हलन्तात् च इति अव्ययम्। अनुवृत्तिः किं किमस्ति अत्र? इकः इति अनुवर्तते, झल् इति अनुवर्तते, सन् इति अनुवर्तते, कित् इति अनुवर्तते। इकः इति पंचमी विभक्तिः, हलन्तात् इति पंचमी विभक्तिः। अनयोः परस्परं किं भवति? विशेषविशेषणभावः। इकः हलन्तात्, झल् सन् कित् एतत् सर्वम् अस्ति वा? इकः हलन्तात् झल् सन् कित्, एवं स्थितिः, एवं वा? इदानीम् इकः इति पंचमी विभक्तिः, हलन्तात् इति पंचमी विभक्तिः। हलन्तात् इत्यस्य वस्तुतः कः अर्थः? प्रायेण सर्वत्र हलन्तशब्दः कथं व्याख्यायते? कः समासः हलन्तशब्दे? मतलब हल है जिसके अंत में बहुव्रीहि समासः। बहुत्र अजन्तः हलन्तः एवं प्रयोगे तावत् वयं सर्वे बहुव्रीहिं पश्यामः तत्र। यदि एवमस्ति तर्हि इकः इत्यस्य विशेषणं भवितुम् अर्हति वा? हल अंत में है जिसके ऐसा जो इक, ऐसा कहेंगे क्या? असंभवः खलु? हल अन्ते यस्य तादृशः इक्, तस्मात् परः झलादि सन् एवं वक्तुं शक्यते वा? न शक्यते। यतोहि एतौ तावत् अच्धर्मः इक् शब्दे, हल् इति अन्यः एव, अज्झलौ पृथक् धर्माणौ। अतः तत्र सामानाधिकरणम् अथवा विशेषविशेषणभावः कर्तुं न शक्यते, एवं वा? पश्यामः। इकः इति पंचमी, हलन्तात् इति पंचमी, अनयोः विशेषविशेषणभावः कल्प्यते। कथम् इक् हलन्तः स्यात्? हलन्तः इक् कथं भवेत्? एवं वा? न सम्भवति। उच्यते हलन्तात् इति नैव बहुव्रीहिः, तर्हि अपि तु कर्मधारयः हल् चासौ अन्तश्च इति। योऽयं हल् अस्ति, सः समीपः। अन्तशब्दस्य कः अर्थः? समीपः इत्यर्थः। समीपवाची अन्तशब्दः। इकः हल् चासौ समीपश्च तादृशः इक् इत्युक्ते इकः समीपवर्ती यः हल् वर्तते तस्मात् परः इत्यर्थः। तेन इक् समीपात् हलः परः इति सिद्ध्यति। अवगतं वा? इक् समीपात् हलः परः, क्षम्यताम्, इक के इमीडिएटली बाद हल होना चाहिए। हाँ जी। इक के जो समीपवर्ती हल है उसके परे या उसके बाद जो झलादि सन है वो कित होगा।
एवं सूत्रार्थः भवति। वृत्तिं पश्यामः। का वृत्तिः? समीपवचनः अन्तशब्दः, हल् चासौ अन्तश्च इति हलन्तः, तेन कर्मधारयसमासः न बहुव्रीहि इति गम्यते। इगन्तात् इत्युक्ते इक्समीपात् हलः परः सन् कीदृशः सः झलादिः, सः किद् भवति इति सूत्रार्थः। इक्समीपात् हलः परः झलादिः सन् किद् भवति इति सूत्रार्थः। उदाहरणार्थं भिदिर् इति धातुः, किम् अवशिष्यते? भिद्। भिद्। अत्र इकारः वर्तते वा भी इत्यत्र? आम्। तस्य समीपवर्ती दकारः वर्तते वा? आम्। तस्मात् परः यदा सन् प्रत्ययः विधीयते, भिद् धातुः भेत्ता इति अनिट्, एवं वा? भेत्ता भेत्तारो भेत्तारः इत्युक्ते अनिट् धातुः, अयं भिद् धातुः अनिट् धातुः। अतः सन् प्रत्यये परे झलादिः सन् कीदृशः अस्ति? इक्समीपात् हलः परः सन् अस्ति झलादिः, सः किद् भवति? इदानीं कित्वे सति किं भवति? गुणाभावः। बिभेत्सति इति न भवति, बिभित्सति इति। एवमेव बुध अवबोधने इति धातुः। बुध अवबोधने इत्यत्रापि इग्वर्णः उकारः, तस्य समीपवर्ती धकारः हल्, तस्मात् परः झलादिः सन्, सः किद् भवति? अतः गुणो न भवति। अनन्तरं एकाचो बशो भष् इति सूत्रेण बकारस्य भकारादेश भष् भावः, धकारस्य चर्त्वं तकारः विभित्सति, तदेव विचार्यते। वितधातुः हलन्तात् गुणाभावः, बिभिद् सन् सन्यङ्गोः इति द्वित्वम् अभ्यासकार्याणि अभ्यासे चर्चा इति लादिशेषः। बिभित् स खरिच इति चरत्वं बिभित्सति। एवं बुभुत्सते इत्यत्र बुधधातोः एकाचोपशो भष् इति भष्त्वं बुभुत्सते। प्रत्युदाहरणानि, यदि अस्मिन् सूत्रे हल् इति नास्ति चेत् अथवा इक् इति नास्ति, इको झल् इत्यस्मात् सूत्रात् इकः इति नानुवर्तते, केवलं हलन्तात् परः झलादिः सन् किद् भवति इति मन्यामहे, तदा किं स्यात्? यजधातुर्वर्तते। यजधातोः किं भवेत्? यजधातुः हलन्तः अस्ति वा? हलन्तः अस्ति, इकः परः हल्, झलादिः सन् अस्ति, तदा झलादिः सन् यदि किद् भवेत्, तदा यजधातोः सम्प्रसारणं प्राप्नोति। झल् इत्येव विवर्तिषते। विवर्तिषते इत्यत्र इडादिः सन्, झलादिः सन् नास्ति, इडादिः सन् अस्ति, अतः अत्र गुणो भवति। पश्यामः, इयक्षते इत्यत्र किम् अस्ति? यजधातोः सन्, यज सन्, तदनन्तरं हलन्ताच्च इति कित्वं न भवति। हल् इक्समीपे नास्ति इति कारणेन, हल् अस्ति परन्तु इक्समीपः नास्ति, अतः सनः कित्वं नास्ति, तेन सम्प्रसारणं न भवति। अनन्तरं सन्यङ्गोः इत्युक्तम् अभ्यासकार्याणि सन्यतः इति इकारादेशः, जकारस्य व्रश्चभ्रश्च इति षत्वं, सकारस्य सकारे परे तस्य षकारस्य षढोः कस्सि इति ककारादेशः, आदेशप्रत्ययोः इयक्षते इति रूपम्। अवगतं वा? संयतः आएगा ना, संयतः। हाँ, संयतः से इकार हो जाएगा। इकार को, हाँ, संयतः से यकार का जो अभ्यास का इकार है वो ई हो जाएगा, सनि अतः। ये जो जकार है उसको आदौ शकारः भवति। अस्य जकारस्य शकारादेशः व्रश्च भ्रश्च सृज मृज यज सूत्रेण, तत्र यज इति धातुः पठितः, अतः जकारस्य आदौ शकारः, शकारस्य सकारे परे षढोः कः सि, सकारे परे शकारस्य ककारादेशः भवति, इयक् स इति भवति। तस्य सकारस्य आदेशप्रत्ययोति शकारः इयक्ष इति धातुः। इयक्ष धातोः आत्मनेपदम्
इयक्षते। आम्। एवं विवर्तिषते। विवर्तिषते इत्यत्रापि वृतुवर्तने इति धातुः, वृतु सन् धातोः कर्मणः इति, तदनन्तरम् आर्धातकस्य डबलादेः इति गिडागमः, तदनन्तरं सन् न झलादिः अतः न कित्वं, तेन न गुणनिषेधः, वर्त ई सन् भवति। सन्यङ्गोः अभ्यासकार्याणि सर्वं विवर्तिषते इति रूपम्। विवर्तिषते। विवर्तिष धातुः विवर्तिषते इति रूपम्। अवगतं वा? अवगतम्। दम्भधातुर्विषये कश्चन विचारः चर्च्यते, संक्षेपेण वदामः। दम्भधातोः सन् प्रत्यये परे धिप्सति धीप्सति इति रूपद्वयं वर्तते। दम्भ इच्छ इति एकं सूत्रं वर्तते तत्रैव अभ्यासप्रकरणे। आप्रजप्रधाम् ईत् दम्भ इच्छ। दम्भधातोः सनि परतः किं भवति? इकारादेशः भवति, ईकारादेशोऽपि भवति। धिप्सति धीप्सति इति। धिप्सति धीप्सति इति धातुः कः? दम्भ इति। अत्र मध्ये मकारः वर्तते। नकारः अयं, नकारस्य अनुस्वारः, अनुस्वारस्य ये परसवर्णः इति पुनः मकारः, दम्भ इति श्रूयते। वस्तुतः अत्र उपधायां नकारः वर्तते। नकारस्य लोपः यावत् न भवति तावत्पर्यन्तं धिप्सति धीप्सति इति रूपं न स्यात्, एवं वा? नो चेत् धिंसति धींसति इति स्यात्। मकारस्य लोपः करणीयः। धिप्सति धीप्सति इत्यत्र धिप्सति धीप्सति इति रूपद्वयं विना नकारलोपम् अथवा विना उपधालोपं न सम्भवति। उपधालोपः कदा भवति? उपधालोपः अनितितां हलोपधाया इति कितिङ् इति विधीयते उपधालोपः। इदानीं सन् प्रत्ययः यदि कित् भवति तदा उपधालोपः भवति, एवं वा? भवतु अत्र कः शङ्का का समस्या इति चेत् दम्भ इच्छ इति इकारादेशः भवति। दम्भ इच्छ इति सूत्रेण इकारादेशे कृते इक् अस्ति वा? इक् अस्ति। तस्मात् परः हलन्तः अस्ति वा धातुः? तस्मात् परः झलादि सन् कित् भवति? कित् प्रत्यये सति किति सति उपधालोपः सिद्ध्यति। दोषः कः इति कित्वं हलन्ताच्च इति सूत्रेण भवति। वस्तुतः दोषः अत्र अस्ति। पश्यन्तु, दम्भधातोः सन्, तदनन्तरं सनीवन्तर्ध इति इडभापपक्षः, दम्भ इच्छ इति सूत्रेण दम्भ इति धातोः अकारस्य इकारादेशः, ईकारादेशः अपि पक्षे भवति, दुर्वचनं भवति, अभ्यासस्य लोपो भवति। अत्र लोपोऽभ्यासस्य इति दिम्भस इति स्थितिः। हलन्ताच्च इति सूत्रेण कित्वं तेन अनिदितां हलोपधायाः इति न लोपः भवति, एवं स्थितिः। परन्तु तदनन्तरं पश्यामः, भकारस्य एकाचोपशो भष् इति सूत्रेण भष्भावः, तदनन्तरम् अभ्यासे चर्चा इति धिप्सति, भकारस्य पकारः धिप्स इति धातुः धिप्सति इति, ईकारपक्षे धीप्सति इति रूपं भवति। वस्तुतः अत्र शङ्का का अस्ति इति चेत् इक्समीपः यः हल् तस्मात् परः झलादि सन् कित् भवति इति सूत्रार्थः वर्णितः, एवं वा? हलन्ताच्च कः अर्थः? इकः समीपवर्ती यः हल् तस्मात् परः झलादि सन् इति उच्यते। अत्र पश्यन्तु, दम्भेः झलादौ सनि इकारादेशे किमस्ति? दम्भ इत्यादि सूत्रेण इकारादेशे कृते दिम्भ इति धातुः, तदनन्तरं झलादि सन्। इदानीम् इक्समीपवर्ती हल् कः? मकारः। तस्मात् परः झलादि सन् अस्ति वा? झलादि सन् समीपवर्ती मकारः, तस्मात् परः भकारः, तस्मात् परः झलादि सन्, एवं वा?
दकारोत्तरः यः इकार इक्समीपवर्ती मकारः यः अस्ति सः तस्य अनन्तरं झलादिसन् नास्ति, अथवा यस्मात् परः भकारात् परः झलादिसन् अस्ति, परन्तु अयं भकारः इक्समीपवर्ती नास्ति, मध्ये मकारः व्यवहितः व्यवधायकः अस्ति। एवं वा? हलन्ताच्च इति सूत्रम् अत्र न प्रवर्तेत। हलन्ताच्च इति सूत्रमिति न प्रवर्तते तर्हि सन् प्रत्ययः किद् न भवति। किद् न भवति चेत् तर्हि उपधालोपोऽपि न भवति। धिप्सति धीप्सति इति रूपं न स्यात्। अवगतं वा? दम्भेः झलादौ सनि इकारादेशे कृते दिम्भ स इति जाते इक्समीपवर्ती यः हल् मकारः तस्मात् परः न झलादि सन्, यस्मात् परः सन् भकारात् परः सन् नासौ भकारः इक्समीपः। एवं वा? एतेन हलन्ताच्च इति सूत्रं न प्रवर्तेत। अतः समाधानं वदति दम्भेः मलोपाभावे अनिष्टं रूपं स्यात्। तदिदानीं किं कर्तव्यं? यदि मकारलोपः न भवति तर्हि धिप्सति धीप्सति इति रूपं कथं साधनीयम् इति चेत् वृत्तिकारः वदति किमिति? दम्भेः हल् ग्रहणस्य जातिवाचकत्वात् सिद्धम्। हलन्ताच्च इत्यत्र हल् पदं वर्तते खलु? हल् पदं हल् व्यक्तिवाचकं नास्ति, अपि तु हल् इति जातिसूचकम्। हल्त्वम् इति। इक्समीपात् हल्त्वं यदि अस्ति हल् जातिः, हल् जातिः इत्युक्ते तत्र व्यक्तिभेदाः न सन्ति इत्यर्थः। दोनों वर्ण एक ही माने जाएंगे। दो हल हैं परंतु वो दोनों ही हल जाति ही कहलाएंगे। इत्युक्ते जातिः नाम किं? का नाम जातिः? ता एव व्यक्तयः त्यक्तभेदाः जातिः इति जातेः एकं निर्वचनं वर्तते। व्यक्तिः जातिः इति पदार्थ दो पदार्थौ स्तः। एवं वा? जातिः एकः इति एकः पदार्थः, व्यक्तिः इति अपरः पदार्थः। गोत्वम् इति कस्य नाम इति चेत् गोत्व ये किसको कहते हैं? गोत्वम् इति व्यवहारः कस्य अस्ति इति चेत् व्यक्तिः नाम एव अस्ति। एवं वा? परन्तु व्यक्तित्वेन तस्य परिगणनं नास्ति। व्यक्तिभेदः, उदाहरणार्थम् एका गौः कृशा वर्तते, एका गौः स्थूला वर्तते, एका गौः कृष्णा वर्तते, एका गौः चित्रा वर्तते। एवं एका गौः सशृङ्गी, एका अशृङ्गी। एवं मन्यामहे। एवं सन्ति गवां भेदः। परन्तु एतेषाम् अवयव अथवा व्यक्तिगत भेदाः ये सन्ति तान् भेदान् यदि पृथक् कुर्मः तर्हि किम् अवशिष्यते? गोत्वं, कृष्णत्वं, बहुवर्णत्वं, शृङ्गित्वं यदि सर्वं पृथक् क्रियते तर्हि किम् अवशिष्यते? कृष्णा गौः, स्थूला गौः, कृशा गौः इति एवं वदामः। तर्हि सर्वत्र ये व्यक्तयः सन्ति तेषां व्यक्तिगतानां भेदानां यदि पृथक् कुर्मः, भेदान् यदि पृथक् कुर्मः तदा किम् अवशिष्टं भवति इति चेत् जातिः अवशिष्टा भवति, गोत्वम् अवशिष्यते, अन्यत् सर्वं त्यक्तम् अस्माभिः। एवं वा? ता एव व्यक्तयः त्यक्तभेदाः जातिः इति जातेः निर्वचनं वर्तते। इत्युक्ते मकारः एकः हल्, भकारः एकः हल् इति उच्यते। एवं वा?
यदि व्यक्तित्वेन पश्यामः तर्हि पवर्गपञ्चमः मकारः पवर्गचतुर्थः भकारः इति एवम् उच्यते व्यक्तिभेदेन। मकारः भिन्नः भकारः भिन्नः इति। एवं वा? पवर्गपञ्चमः मकारः पवर्गचतुर्थः भकारः इति कृत्वा मकारभकारयोर्मध्ये भेदः वर्ण्यते। अयं भेदः व्यक्तिगतभेदः। यदि व्यक्तिगतानां तृतीय अयं चतुर्थः अयं पञ्चमः इति यदि भेदान् अपाकुर्मः तर्हि किम् अवशिष्यते? हल्त्वम्। एवं वा? हल्त्वमेव अस्ति। अनयोर्मध्ये हल्त्वम् एकं समानम् एकमेव अस्ति। एवं वा? इक्समीपात् हल्त्वम् यदस्ति, हल्त्वं तु पृथक् स्वतन्त्ररूपेण न तिष्ठति। जातिः व्यक्तिं विना न तिष्ठति। एवं वा? अतः तत्र तु विवक्षितः कः अर्थः इति चेत् हल्पदेन हल् जातिरेव विवक्षितः, परन्तु जातिः स्वतन्त्ररूपेण न तिष्ठति इति कारणेन तदाश्रयः व्यक्तिः स्वीक्रियते। परन्तु व्यक्तिगतभेदाः अत्र न परिगण्यन्ते। अवगतं वा? एतेन दम्भ इच्छसूत्रेण यदा इकारादेशो भवति तदनन्तरम् इक्समीपात् हल् इत्युक्ते हल्त्वम्, तत् मकारभकारो उभौ अपि। तस्मात् परः झलादिः सन् अस्ति इति कारणेन पुनः तत्र कित्वं भवति। तेन कित्वे कृते उपधालोपः सिद्ध्यति। धिप्सति धीप्सति। अवगतं वा? दम्भेः हल् ग्रहणस्य जातिवाचकत्वात् सिद्धम्। एतेन हलन्ताच्च इत्यपि सूत्रं परिसमाप्तम् भवतु। अवगतं वा सर्वम्? इको झल् हलन्ताच्च अत्र परिसमापयामः।